नमस्सर्वेभ्यः। अद्य लघुसिद्धान्तकौमुद्याः समासप्रकरणे तत्पुरुषसमासे तृतीयः पाठः। अद्य वयं पञ्चमी तत्पुरुषं षष्ठी तत्पुरुषं च पश्यामः। यदि समयः अस्ति तर्हि एकदेशीसमासम् अपि पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। कोऽपि पठति वा? पठतु। नमस्ते। श्रूयते वा? हा श्रूयते। अथ तत्पुरुषः तत्पुरुषः अधिकारः अयं प्राग् बहुव्रीहिः द्विगुश्च बहुव्रीहेः बहुव्रीहेः द्विगुश्च द्विगुरपि तत्पुरुषसम्यकः स्यात्। द्वितीय श्रुत अतीत पतित गत अध्यस्त प्राप्त आपन्नैः द्वितीयान्तं श्रुतादिप्रकृतिकैः सुबन्तैः सह वा समस्यते स च तत्पुरुषः कृष्णं श्रुतः कृष्णश्रुत इत्यादि। तृतीया तत्कृतार्थेन गुणवचनेन तृतीयान्तं तृतीयान्त अर्थकृतगुणवचनेन अर्थेन च सह वा प्राग्वत् शङ्कुलया खण्डः शङ्कुला खण्डः धान्येन अर्थो धान्यार्थः तत्कृतेति किम् अक्षणाकाणः कर्तृकरणे कृता बहुलं कर्तरी करणे च सुदन्तेन बहुलं प्राप्त हरिणा प्रातो प्रातः नखभिन्नः कृग्रहणे गतिकारक पूर्वस्याग्रहणं नखनिर्भिन्नः। धन्यवादः। मातङ्गी चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः चतुर्थ्यन्तार्थाय यत् तद्वाचिना अर्थादिभिश्च चतुर्थ्यन्तं वा प्राग्वत् यूपायदारु यूपदारु तदर्थेन प्रकृतिविकृतिभावः एव इष्टः। तेनेह न दन्धनाय स्थाली अर्थेन नित्यसमासः विशेष्यलिङ्गिका चेति वक्तव्यम्। युजार्थः सूपः युजार्थाय वा भूः युजार्थम् अयः भूतबलिः गोहितं गोसुखं गोरक्षितम्। ह्यः तृतीया तत्पुरुषः चतुर्थी तत्पुरुषश्च अधीतः। तत्र तृतीया तत्कृतार्थेन गुणवचनेन सूत्रार्थः कः? तत्कृतेन गुणवचनेन तत्कृतेन अर्थेन च सह तृतीयान्तं समस्यते। यत्र तृतीयान्तपदार्थः गुणवचनस्य हेतुः अथवा तृतीयान्तपदार्थः अर्थस्य नाम धनस्य हेतुः तादृशस्थले समासः भवति। शङ्कुलया खण्डः, तत्र खण्डः इति गुणवचनं खण्डनरूपक्रियायां हेतुः शङ्कुला, अतः शङ्कुलया खण्डः शङ्कुलाखण्डः। धान्येन अर्थः धनम् इत्यर्थः, तत्र धनस्य हेतुः धान्यं धान्यार्थः इत्यत्र समासः। कर्तृकरणे कृता बहुलं कर्तरी करणे च तृतीया कृत् कृदन्तेन सह समस्यते। हरिणात्रातः हरित्रातः नखैः भिन्नः नखभिन्नः। मया पुनः पुनः उच्यते
यदा उत्तराणि लिख्यन्ते तदा सर्वाणि उदाहरणानि लेखनीयानि. केवलम् एकेन उदाहरणेन पूर्णाः अङ्काः न लभ्यन्ते. कर्तृकरणे कृताबहुलम् इत्युक्त्वा केवलं हरित्रातः इति लिख्यते चेत् पूर्णाः अङ्काः न भवन्ति. सूत्रे यावन्तः अंशाः सन्ति अथवा यावन्ति पदानि सन्ति तेषां सर्वेषामपि उदाहरणं दातव्यम्. तत्र विवरणमपि दातव्यं. केवलं हरित्रातः इत्युक्ते अहम् अवगच्छामि, किन्तु अत्र हरिशब्दः कर्ता, कर्तृवाचकं हरिणा इति तृतीयान्तं, त्रात इति कृदन्तेन सह समस्यते इति लेखनीयं. लेखने का दरिद्रता, सुभाषितमस्ति वचने का दरिद्रता इति. एवं परीक्षायां लेखने दरिद्रता न प्रदर्शनीया. यद् ज्ञायते तत्सर्वमपि लिख्यते चेदेव यः मौल्यमापनं करोति सः अवगच्छति भवद्भिः अवगतम् इति सः अवगच्छति. नो चेत् ज्ञात्वा लिख्यते वा केवलं कण्ठस्थं कृत्वा लिख्यते वा इति न ज्ञायते. यु हाव् टु एक्स्प्लेन् द एक्साम्पल्, यु हर् टु गिव् वन् एक्साम्पल् ईच् फार् एव्री आस्पेक्ट् आफ् द सूत्र एण्ड् आल्सो एक्स्प्लेन् वै दिस् सूत्र इस् अप्लिकबल् देर्. यु हेव् टु से हरि इस् कर्ता एण्ड् इट् इस् कम्बैनिङ्ग् वित् त्राता विच् इस् अ कृदन्त. सिमिलर्ली इफ् यु रैट् नखभिन्नः, नखैः इस् द करणे तृतीया, भिन्न इस् अ कृदन्त. सो यु हेव् टु अनलैज् आल् दट्. सो वै डस् द समास नाट् हेपन् इन् अदर् केसस्? सो यु हेव् टु अण्डर्स्टाण्ड् दट् एण्ड् रैट् इट् आल्सो. तादर्थे चतुर्थी समासं सोदाहरणं विवृणुत. अत्र आदौ सूत्रं लेखनीयं, चतुर्थी तदर्थार्थबलिः ससुखरक्षितैः इति सूत्रेण तादर्थ्ये चतुर्थ्यन्तस्य तदर्थेन सह समासः विधीयते. तादर्थ्ये प्रकृतिभावे एव इष्टः इति वार्तिकबलेन यत्र तादर्थ्ये प्रकृतिविकृतिभावः दृश्यते तत्र एव समासः. उदाहरणार्थं यूपदारु अथवा कुण्डलसुवर्णम्. अत्र यूपः दारु यूपार्थः तदर्थः, तत्र च प्रकृतिविकृतिभावः अस्ति अतः समासः भवति. रन्धनाय स्थाली इत्यादिषु प्रकृतिविकृतिभावः नास्ति इत्यतः समासः न भवति. अर्थशब्देन सह तृतीया चतुर्थी तत्पुरुषयोः भेदं विवृणुत. अत्रापि सूत्रं लेखनीयं. व्याकरणशास्त्रे यदा किमपि उत्तरं लेखनीयं तत्र सूत्रं भवेदेव. तत्र प्रश्ने प्रष्टव्यम् इति नास्ति. सूत्रं विना लिख्यते चेत् तस्य प्रामाण्यं न भवति. तृतीया तत्कृतेन तत्कृतार्थेन गुणवचनेन इत्यनेन तृतीयान्तस्य अर्थशब्देन सह समासः विधीयते. चतुर्थी तदर्थार्थ इति सूत्रेण चतुर्थ्यन्तस्य अर्थशब्देन समासः विधीयते. तत्र तृतीयासमासे तृतीयान्तार्थः अर्थे हेतुः, अर्थशब्दश्च धनवाचकः. चतुर्थीसमासे अर्थशब्दः प्रयोजनवाचकः, तेन सह नित्यसमासः भवति. वार्तिकेन अर्थेन सह नित्यसमासः, विशेष्यलिङ्गता अपि भवति. अतः द्विजार्थः द्विजार्था द्विजार्थम् इति त्रिषु लिङ्गेषु अपि समासः भवति इत्येतावल्लेखनीयम्. अस्तु अग्रे कुत्र किं समस्तपदम्, एतेषु वाक्येषु समस्तपदं कुत्र इति समस्तपदं चिह्नितं. तत्र विग्रहः समासविधायकं सूत्रं च वदन्ति वा एकैकशः? प्रह्लादः बाल्यादपि भगवच्छ्रितः. सुधा भगवच्छ्रुतः भगवन्तं श्रुतः. अत्र द्वितीया श्रुत अतीत पतित पतित गतात्यस्त अतीत गतात् गत अत्यस्त प्राप्त आपन्न पतितगतात्यस्तप्राप्तापन्नैः इत्यनेन श्रितशब्देन सह भगवन्तम् इति द्वितीयान्तस्य समासः. शुभा भगिनी.
प्रह्लादस्य प्रभावेण गुरुकुले इतिहरि सम्पन्नम्। अव्ययी भावसमासः वीप्सायां शब्दप्रादुर्भावे हरिशब्दस्य प्रकाशः इति हरि सूत्रं किं भगिनि सूत्रम् समासविधायकं सूत्रम् अव्ययं पठामि अव्ययं विभक्ति समीप समृद्धि विरुद्धि अर्थाभाव अत्यय असंप्रति शब्द प्रादुर्भाव पश्चात यथा अनुपूर्व यौगपद्य सादृश्य संपत्ति साकल्य अंतवचनेषु इति सूत्रेण अव्ययी भावः। व्याकरणसूत्राणि छन्दोवत् छन्दोवत् सूत्राणि भवन्ति इति, अतः वेदपारायणेन यत् पुण्यफलं तत् व्याकरणसूत्राणां पारायणेन अपि भवति, अतः पारायणं वा कर्तुं शक्यते, न कश्चित् दोषः। राघवी सर्वे राक्षसबालाः अनुप्रह्लादं हरिनाम जपन्तः समचरन् प्रह्लादस्य पश्चात् अव्ययं विभक्ति समीप समृद्धि विरुद्धि अर्थाभाव अत्यय सम्प्रति शब्दप्रादुर्भाव पश्चाद् यथा सादृश्य संपत्ति साकल्यो सूत्रेण सम्यक् अनुप्रह्लादं प्रह्लादस्य पश्चात् हरिनाम जपन्तः समचरन् इत्यर्थः। समुद्रवतितः प्रह्लादः विष्णुरक्षितः समुद्रपतितः समुद्रं पतितः इति द्वितीय तत्पुरुषः सूत्रं न जानामि। द्वितीया श्रित अतीत पतित गत अत्यस्त प्राप्तापन्नैः इत्यनेन समासः समुद्रं पतितः समुद्रपतितः विष्णुरक्षितः विष्णुरक्षितः विष्णुना रक्षितः विष्णुना विष्णु सूत्रं समासविधायकं समास रक्षितः श्रितातीत पतित गतात्यस्त सः द्वितीया समासः तृतीया विष्णुना तृतीया ओ रक्षितः खलु कर्तृकरणे तृतीय कर्तृकरणे कृतापपुल कृत् रक्षितरणे विष्णुः कर्ता रक्षणस्य कर्ता अतः कर्तृकरणे कृता बहुलम् इत्यनेन तृतीया तत्पुरुषः। नागदष्टं प्रह्लादम् अपि इत्यस्ति नागदष्टं प्रह्लादं भक्तहितः नारायणः ररक्ष नागदष्टम् नीरजा भगिनि नागेन तृतीया सूत्रं कर्तृकरणं कर्तृकरणे कृता बहुलं नागेन दष्टः अथवा नागैः दष्टः बहवः सर्पाः आसन् अतः नागैः दष्टः नागदष्टः तं नागदष्टं यत्र अन्या विभक्तिः अस्ति तत्र सर्वनामपदेन सा विभक्तिः निर्दिश्यते नागैः दष्टः नागदष्टः तं नागदष्टं प्रह्लादं तृतीय कर्तृकरणे कृता बहुलम् इत्यनेन समासः। भक्तहितः भक्ताय हितः चतुर्थी तत्र्थः चतुर्थी तदर्थार्थबलिहितैः बलिहितसुखरक्षितैः भक्ताय हितः
अथवा भक्तेभ्यः हितः अर्थः समानः नारायणः ररक्ष चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः सस्तम्भभङ्गं महत् सिंहगर्जनम् आविर्बभूव सुधा स्तम्भभङ्गेन युगपत् समीपसमृद्धि अर्थाभाव अत्यय असम्प्रति शब्दप्रादुर्भाव पश्चात् आनुपूर्वयौगपत्य सादृश्य सम्पत्ति साकल्य अन्तवचनेषु सम्यक् इति अव्ययीभावसमासः सस्तम्भभङ्गं स्तम्भभङ्गेन युगपत् सो सैमल्टेनियस्लि दट् इस् आस् द पिल्लर् ब्रोक् सो सैमल्टेनियस्लि देर् वास् द सिंहगर्जनम् इत्यर्थः अत्र अव्ययीभावे चाकाले इत्यनेन सः इत्यस्य स आदेशः सः इति अव्ययेन समासः अव्ययीभावे चाकाले इत्यनेन आदेशः भवति शुभा भगिनी प्रह्लादस्य रक्षणार्थः महाविष्णोः नृसिंहावतारः रक्षणाय इदम् इदं किं भवति रक्षणाय किं लिङ्गम् अयम् अयं रक्षणाय अयं कः अवतारः रक्षणार्थः अतः रक्षणाय अयं रक्षणार्थः चतुर्थी नमस्ते महोदय चतुर्थी तत्पुरुष सूत्रमासः सूत्रं न जानामि भगिनि चतुर्थी तदर्थार्थ बलिहित सुख रक्षितैः इत्यनेन समासः नखनिर्भिन्नं हिरण्यकशिपोः उदरं राघवि कर्तृकरणे कृता बहुलं कृग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति वार्तिकेन नखैः निर्भिन्नं नखनिर्भिन्नं कर्तृकरणे कृता बहुलमित्यत्र गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषया निर्भिन्न इत्यस्य इत्यनेन सह अपि समासः भवति देवाः बालं प्रह्लादम् उपनरसिंहं प्रेषितवन्तः नरसिंहस्य समीपम् अव्ययीभावसमासः अव्ययं विभक्ति अव्ययं विभक्ति इत्यादिना उप इति अव्ययस्य समासः नरसिंहशब्देन अनुरूपं नेत्र अनुरूपं रूपस्य योग्यं योग्यतार्थे अव्ययीभावः अव्ययं विभक्ति इत्यादिना योग्यार्थे अव्ययीभावसमासः अनुरूपम् अद्य अग्रे गच्छामः पञ्चमी तत्पुरुषः द्वितीया तृतीया चतुर्थी अभूत् इदानीं पञ्चमी पञ्चमी भयेन इति सूत्रं पञ्चमी इति प्रथमान्तं भयेन इति तृतीयान्तं समासः सुप्सुपा तत्पुरुषः बहु सरलं सूत्रं विधिसूत्रं येन पञ्चमी तत्पुरुषः विधीयते पञ्चम्यन्तं भयशब्देन सह समस्यते पञ्चमी विभक्त्यन्तं भयम् इति पदेन सह समस्यते सः तत्पुरुषः इत्यर्थः भयशब्देन योगे पञ्चमी विभक्तिः कथं भवति गीत्रार्थानां भयहेतुः इति सूत्रेण किं विधीयते किं विधीयते पञ्चमी विभक्तिः विधीयते वा सूत्रेण भयार्थानां त्राणार्थानां च प्रयोगे गीत्रार्थानां भयहेतु इत्यनेन अपादानसंज्ञां प्राप्य उपादाने पञ्चमी इत्यनेन पञ्चमीभक्तिः भवति
कारकं भीतार्थानां भयहेतुः इति कारकविधायकं सूत्रं तत्र कारके अपादाने विहिते अपादाने पञ्चमी इत्यनेन पञ्चमी विभक्तिः भवति भीतार्थानां भयहेतुः अपादाने पञ्चमी तस्याः पञ्चम्याः भयशब्देन सह समासः भवति चोरात् भयं चोरभयम् इति उदाहरणं बहु सरलं किन्तु अत्र कश्चन अत्र प्रक्रिया सरलमेव भयं चोरात् इति स्वीकुर्मः भयसु चोर ङसि पञ्चम्यन्तस्य पञ्चमी भयेन इति तत्पुरुषसमासः सुपोधातुप्रातिपदिकयोः इति सुब्लुक् उपसर्जनं पूर्वं सूत्रे पञ्चमी इति प्रथमान्तं प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यनेन उपसर्जनसंज्ञाया उपसर्जनं पूर्वम् इत्यनेन पूर्वनिपातः भवति चोर भय सु औजस् इत्यादिना सुप्रत्यये चोरभय सु नपुंसकलिङ्गे सुप्रत्ययस्य अम् आदेशः भवति अतो अम् इति सूत्रेण अत एव फलं ज्ञानं सर्वत्रापि अदन्तं यत्र भवति अङ्गं तत्र नपुंसकलिङ्गे सुप्रत्ययस्य स्थाने अमादेशः भवति अतः अतो अम् इत्यनेन अमादेशः चोरभय अम् अमिपूर्वः इत्यनेन पूर्वरूपे चोरभयम् इति रूपं प्रथमाविभक्तौ एकवचने चोरात् भयं भयं चोरात् उभयथापि विग्रहे समासः तु चोरभयम् इत्येव अत्र एकं वार्तिकमस्ति वस्तुतः लघुसिद्धान्तकौमुद्याम् इदं वार्तिकं न दीयते तथापि ज्ञातव्यम् इत्यतः प्रस्तूयते न केवलं भयशब्दः भय भीत भीति भीभिरिति वाच्यम् इति वार्तिकं पाणिनिना केवलं पञ्चमी भयेन इति उक्तं तदपेक्षया पञ्चमी भयभीत भीति भीभिः इति वक्तव्यम् आसीत् अर्थात् एतैः सर्वैः शब्दैः सह समासः भवति भीतः व्याघ्रात् भीतः व्याघ्रभीतः व्याघ्रात् भयं व्याघ्रभयं भवति व्याघ्रात् भीतः व्याघ्रभीतः सर्पात् भीतिः सर्पभीतिः वृश्चिकात् भीः वृश्चिकभीः भीः भीतिः भयं त्रयमपि समानार्थकं फियर् इत्येव अर्थः भीत इत्यत्र तु यः भयेन युक्तः सः भीतः ही हू इस् अफ्रेड् इट् केन् आल्सो बि भीता इत्यपि भवितुम् अर्हति एवम् एतैः चतुर्भिः शब्दैः पञ्चमीसमासः भवति न केवलं भयशब्देन भय भीत भीति भीभिरिति वाच्यम् इति वार्तिके वार्तिकम् अस्ति अवगतं केऽपि प्रश्नाः इदं पञ्चमीतत्पुरुषविधायकं प्रथमं सूत्रम् इतोपि एकं सूत्रम् आल्सो कृदन्त लैक् गीतः क्तिन् लैक् कृति गति पञ्चमी भयेन अग्रिमं सूत्रमस्ति स्तोकान्तिकदूरार्थकृच्छ्राणि क्तेन स्तोक अन्तिकदूर अर्थकृच्छ्राणि क्तेन स्तोकान्तिकदूरार्थकृच्छ्राणि इति प्रथमाविभक्तौ बहुवचनं क्तेन इति तृतीयाविभक्तौ एकवचनं समासः सुप्सुपा तत्पुरुषः इति सर्वमपि अस्ति कः अर्थः एते शब्दाः स्तोक अन्तिकदूरार्थाः अर्थः इति अस्य मीनिङ्ग् इत्यर्थः तृतीया तत्कृतार्थेन इत्यत्र अर्थशब्दस्य वित्तम् इत्यर्थः चतुर्थी तदर्थार्थ इत्यस्य प्रयोजनमित्यर्थः अत्र तु अर्थः इत्युक्ते अर्थः मीनिङ्ग् इत्येव अर्थः
स्तोकार्थाः शब्दाः, अन्तिकार्थाः शब्दाः, दूरार्थाश्च ये शब्दाः, कृच्छ्रशब्दः, एतानि पदानि क्तेन क्तप्रत्ययान्तेन, क्त इति कृत्प्रत्ययः, गतः, भुक्तः, भीतः इत्यादि क्तप्रत्ययः क्तप्रत्ययान्तेन सह समस्यन्ते, सः तत्पुरुषः इत्यर्थः. सो पञ्चमी इति अनुवर्तते अत्र, अतः पञ्चम्यन्ताः एते शब्दाः, अर्थवत्तः पञ्चमी इत्यस्यापि अनुवृत्तिः अस्ति. पञ्चम्यन्ताः एते शब्दाः क्तप्रत्ययान्तेन सह समासं प्राप्नुवन्ति. इदमपि विधिसूत्रं, पञ्चमी तत्पुरुषसमासः विधीयते. स्तोकार्थकाः, अन्तिकार्थकाः, दूरार्थकाः शब्दाः, कृच्छ्रशब्दः च समर्थेन क्तप्रत्ययान्तेन सह समस्यन्ते, सः तत्पुरुषः इति सूत्रस्य अर्थः. अर्थः लघुकौमुद्यां न दीयते, अयम् अर्थः. स्तोकं नाम किं? स्वल्पं, लेशः इत्यर्थः. लिटिल् इत्यर्थे स्तोकशब्दः. स्वल्पं, लेशः इत्यादि सर्वेपि स्तोकार्थाः. स्तोकम् इत्यस्मिन् अर्थे ये ये शब्दाः. अल्पम् इत्यपि अस्ति. अन्तिकम् इत्यस्य समीपं, निकटं, नियर् इत्यर्थः. दूरं, विप्रकृष्टं, फार् इत्यर्थः. सो वर्ड्स् विच् मीन् लिटिल्, नियर् एण्ड् फार्. ततः कृच्छ्रं, कृच्छ्रं नाम अत्यन्तं कठिनं, कष्टम् इत्यर्थः, वेरि डिफिकल्ट् इत्यर्थः. एतेषां शब्दानां पञ्चम्यन्तं क्तप्रत्ययान्तेन समस्यते इत्यर्थः. अतः इदानीं स्तोकात् मुक्तः इति एकम् उदाहरणम्. स्तोकात् मुक्तः, मुक्तः रिलीस्ड् वेरि ईज़िलि वित् वेरि लिटिल्. कश्चित् किमपि चौर्यं कृतवान्, सः न्यायाधीशः किञ्चित् किमपि फैन् दत्त्वा त्यक्तवान् इत्यर्थे स्तोकान् मुक्तः. सुलभतया, अत्यन्तम् अल्पेन सः विमुक्तिं प्राप्तवान् इत्यर्थे स्तोकात् मुक्तः. स्तोकात् इति पञ्चम्यन्तस्य, मुक्त इति क्तप्रत्ययान्तेन सह समासः भवति. अत्र कश्चित् विशेषः अस्ति, पञ्चम्याः स्तोकादिभ्यः इति सूत्रम्. इदं समाससूत्रं न, षष्ठाध्याये अस्ति, षष्ठाध्याये तृतीयपादे पञ्चम्याः इति षष्ठी विभक्तिः, स्तोकादिभ्यः इति पञ्चमी विभक्तिः. अलुक् उत्तरपदे इति अधिकारः. अलुगुत्तरपदे इति षष्ठाध्यायस्य तृतीयपादस्य प्रथमं सूत्रम्. तस्मिन् पादे उत्तरपदे परे पूर्वपदस्य कार्याणि. सो दिस् पाद डील्स् वित् आपरेशन्स् विच् वी आर् पर्फार्मिङ्ग् आन् द पूर्वपद, दट् इस् वेन् फालोड् बै उत्तरपद. उत्तरपदे परे यानि कार्याणि भवन्ति तानि कार्याणि अस्मिन् पादे उच्यन्ते. उत्तरपदे इति अधिकारः, पादे सम्पूर्णतया सर्वत्र अस्ति. यदि स्मरन्ति, समासप्रक्रियायां समासविधानं भवति, ततः समासे प्रत्ययानां लोपः भवति, समासान्तप्रत्ययः कदाचित् भवति, पूर्वपदे कदाचित् विशेषः भवति, उत्तरपदे विशेषः भवति. यथा विश्वं मित्रं यस्य सः इत्यर्थे विश्वमित्र इत्यस्ति, तत्र विश्वामित्रः इति दीर्घः भवति. कथं भवति? उत्तरपदे परे विश्वशब्दस्य दीर्घः विधीयते मित्रे चर्षौ इति सूत्रेण. मित्रशब्दे उत्तरपदे विश्वशब्दस्य दीर्घः भवति इति. इदं विशिष्टं कार्यं, पूर्वपदे विशेषः. एवं महान् राजा, तत्र महत् राजन् इति स्थिते, महत् इत्यत्र आकारः आदेशः विधीयते, महाराज इत्यत्र. एवं पूर्वपदं, पूर्वपदस्य यत् कार्यं भवति समासे, तानि कार्याणि अस्मिन् पादे षष्ठाध्यायस्य तृतीयपादे उच्यन्ते. तत्र प्रथमं कार्यमस्ति अलुक् इति. अलुक् इत्यपि अधिकारः. अलुक् इत्युक्ते किं? न लुक् अलुक्. लुक् इत्युक्ते किम्?
लुक् इत्यस्य कः अर्थः? लोपः इत्यर्थः। समासे लुक् कुत्र भवति? सामान्यतः सर्वेषु समासेषु लुक् कुत्र भवति? सुपोधातुप्रातिपदिकयोः। सुपोधातुप्रातिपदिकयोः इत्यनेन सुब्लुक् अर्थात् यानि पदानि समस्यन्ते, सुबन्ताः एव समस्यन्ते, तेषां सुप् प्रत्ययस्य लुक् भवति। अलुक् इत्युक्ते लुक् न भवति। कस्य? पूर्वपदस्य। उत्तरपदे परे पूर्वपदस्य लुक् न भवति, केषुचित् समासेषु न भवति, प्रायः सर्वत्र भवति। राजपुत्रः, सीतापतिः, इदानीम् एतावद् यद्यद् दृष्टं यथा कूपपतितः, धान्यार्थः, हरित्रातः, गोहितं, सर्वत्रापि लुक् भवति, किन्तु केषुचित् समासेषु लुक् न भवति। तादृशसमासः अलुक् समासः इति उच्यते। अत्र अलुगुत्तरपदे इत्यत्र अलुक् समासस्य आरम्भः। इदं विधिसूत्रम् अलुक् विधानं नाम लुगभावः विधीयते, लुकः अभावः विधीयते। अलुगुत्तरपदे इति अधिकारः स्तोकादिभ्यः परा या पञ्चमी तस्याः अलुक् स्यात् उत्तरपदे इति सूत्रार्थः। स्तोकादिभ्यः परा या पञ्चमी, स्तोक अन्तिक दूर कृच्छ्र एतेभ्यः या पञ्चमी विभक्तिः अस्ति तस्याः अलुक् भवति, तस्याः लुक् न भवति इत्यर्थः। अलुक् समासस्य विषये किञ्चित् जानीमः। अलुक् समासः पृथक् समासः न। तत्पुरुषः, अव्ययीभावः, बहुव्रीहिः, द्वन्द्वः इत्यस्ति। अलुक् समासः इति एतेभ्यः भिन्नः कश्चित् समासः न। एतेषु समासेषु यदा पूर्वपदाद् विभक्तिप्रत्ययस्य लुक् निषिध्यते, पूर्वपदम् उत्तरपदं भवति, सामान्यतः किं भवेत्? प्रत्ययस्य लोपः भवेत्। केषुचित् तस्य प्रत्ययस्य लोपः निषिध्यते, स एव अलुक् समासः इत्युच्यते। तत्र अलुक् समासे विग्रहसमासयोः रूपभेदः न भवति। यत्र अलुक् अस्ति, पूर्वपदस्य लुक् न भवति, तत्र श्रोतुं विग्रहवाक्यं समस्तपदं समानमिव दृश्यते। किन्तु तत्र समासः किमर्थं क्रियते तर्हि इति चेत् प्रयोजनम् अस्ति। एकं समासस्वरः, उदात्तः, अनुदात्तः, स्वरितः इति त्रीणि स्वराणि सन्ति। समासे कृते स्वरः भिन्नः, समासे अकृते स्वरः भिन्नः। तत्पुरुषसमासे विशिष्टः स्वरः भवति। वेदेषु इदं प्रयोजनं भवति, स्वरे भेदः भवति समासे कृते। यद्यपि श्रोतुं समानं भवति, समासे कृते स्वरे भेदः भवति। द्वितीयं क्रम अभेदः। यदा विग्रहवाक्यम् उच्यते तदा स्तोकात् मुक्तः, मुक्तः स्तोकात् इति उभयथापि प्रयोगः कर्तुं शक्यते। किन्तु समासे पूर्वपदं किं भवति? उपसर्जनत्वात् स्तोक इत्येव पूर्वपदं भवति, स्तोकान्मुक्तः इत्येव प्रयोगः भवति। क्रम अभेदः, एतद्वयमपि समासस्य प्रयोजनम्। इदानीम् उदाहरणं पश्यामः। स्तोकात् मुक्तः, अत्र अलुक् समासस्य प्रसिद्धानि बहूनि उदाहरणानि सन्ति। परस्मैपदम्, आत्मनेपदं, तत्र परस्मै इति चतुर्थी पदम् इत्यस्ति, परस्मैपदम् इत्येव समासः। तत्र परस्मै इत्यत्र विभक्तिः श्रूयते। आत्मनेपदं, युधिष्ठिरः, युधि स्थिरः, युधि इति सप्तमी, सप्तम्याः अलुक्, एतादृशाः समासाः अलुक् समासाः इति उच्यन्ते। अत्रापि अस्ति स्तोकान् मुक्तः इति समस्तपदं, स्तोकात् मुक्तः इति विग्रहः, अत्रापि स्तोकान् मुक्तः, सन्धिः तु कर्तुं शक्यते एव, स्तोकान् मुक्तः इति समासः। कथं प्रक्रिया? स्तोक नसि, नसि इति पञ्चमी, स्तोक नसि, मुक्त सु,
श्लोकान्तिकदूरार्थकृच्छ्राणिक्तेन इत्यनेन समासः भवति. तत्र पञ्चम्या स्तोकादिभ्यः इति पञ्चम्याः अलुक् वस्तुतः किं भवेत् स्तोकमुक्त इति भवेत् किन्तु पञ्चम्याः अलुक् अतः पञ्चमी प्रत्ययः श्रूयते स्तोक ङसि मुक्त उत्तरपदे यः प्रत्ययः तस्य लुक् भवति सुपोधातुप्रातिपदिकयोः इत्यनेन केवलं पञ्चम्याः पूर्वपदात् प्रत्ययस्य एव अलुक् अलुक् सर्वदापि पूर्वपदस्य एव उत्तरपदस्य अलुक् न भवति कुत्रापि. सो स्तोक ङसि मुक्त ङसि इत्यस्य लुक् न भवति. इदानीं स्तोक ङसि मुक्त इति समासः समासात् सु औजस् इत्यनेन सुप्रत्ययः क्रियते. तत्र ङसि इत्यस्य आत् इति आदेशः यथा राम रामात् टा ङसि ङसा मिनात्स्याः इति सूत्रेण ङसि प्रत्ययस्य आत् इति आदेशः भवति. अकस्सवर्णे दीर्घः स्तोकात् मुक्तः मुक्तः इत्यत्र सु ससजुषोरुः खरवसानयोर्विसर्जनीयः स्तोकात् मुक्तः. यरोऽनुनासिके अनुनासिको वा इत्यनेन अनुनासिके स्तोकान् मुक्तः इति समासः. स्तोकात् मुक्तः इति विग्रहः स्तोकान् मुक्तः इति समासः. समासः विग्रहः च समानं भवति भेदः न ज्ञायते किन्तु तत्र स्वरे भेदः भवति. क्रमः सर्वदा स्तोकादित्येव पूर्वं भवति मुक्तः स्तोकात् इत्यत्र समासः समासः क्रियते चेत् स्तोकान् मुक्तः इत्येव भवति. अवगतम् अलुक् समासस्य विषयः. प्रश्नाः सन्ति वा? अन्यानि उदाहरणानि पश्यामः सूत्रस्य. स्तोक अन्तिक दूरार्थ कृच्छ्र इत्यस्ति. अन्तिकात् आगतः अन्तिकादागतः इत्येव समासः. तत्र समीपात् समीपे एव अस्ति समीपादेव आगतः इत्यर्थः. अभ्यासादागतः अभ्यासशब्दस्यापि समीप इत्येव अर्थः. अभ्यासादागतः दूरादागतः दूरादागतः इति समस्तं पदम्. अत्र यद्यदुदाहरणं दीयते सर्वोऽपि समासः. विग्रहः इव श्रूयते किन्तु अलुक् समासः. कृच्छ्रादागतः कृच्छ्रं नाम कष्टं बहु कष्टेन सह आगतः इत्यर्थः. कृच्छ्रादागतः कृच्छ्रान्मुक्तः कृच्छ्रादुत्तीर्णः. सो पास्ड् वित् ग्रेट् डिफिकल्टि जस्ट् पास् कृच्छ्रादुत्तीर्णः कृच्छ्राज्जीवितः सो सर्वैव्ड् वित् डिफिकल्टि इत्यादिषु अर्थेषु अयं समासः भवति. स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन इत्यनेन पञ्चमी तत्पुरुषसमासः. पञ्चम्या स्तोकादिभ्यः इत्यनेन पञ्चम्याः अलुक् च भवति. कृच्छ्रशब्दस्य पर्यायपदानि न उपयुज्यन्ते यतोहि स्तोकान्तिकदूरार्थ कृच्छ्राणि इति विशिष्य पाणिनिना प्रयत्नः कृतः. स्तोक इत्यस्य पर्यायपदानि भवन्ति तेषां समासः भवति. अन्तिकशब्दस्य पर्यायपदानामपि समासः भवति. दूर इत्यस्य अन्ये समानार्थकाः तेषां भवति किन्तु कृच्छ्र अस्यैव शब्दस्य भवति. अस्मिन् अर्थे अन्येषां शब्दानाम् अयं समासः न भवति. अवगतम्? एवं पञ्चमी तत्पुरुषस्य सूत्रद्वयमस्ति. पञ्चमी भयेन इति प्रथमं सूत्रं स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन इति द्वितीयं सूत्रं. द्वितीया तृतीया चतुर्थी पञ्चमी तत्पुरुषः ज्ञातः. अग्रिमः षष्ठी तत्पुरुषः यथा विभक्तौ
षष्ठी विभक्तिः अत्यन्तं सरला एवं समासे अपि षष्ठी अन्यत् किमपि न निर्दिश्यते केन सह अन्येषु सर्वेषु समासेषु पूर्वपदं किम् उत्तरपदं किं कुत्रापि नियमः अस्ति द्वितीया श्रित अतीत पतित गत अत्यस्त प्राप्त आपन्न तृतीया अर्थशब्दः अथवा गुणवचनः अथवा कृदन्तः कर्तृकरणे चतुर्थी तदर्थ अर्थ बलिहित सुख रक्षित पञ्चमी भयभीत भीति भी अथवा पूर्वपदे स्तोक अन्तिक दूरार्थ कृच्छ्र एवं सर्वत्र नियमः अस्ति समास इज वेरी रिस्ट्रिक्टेड सो इट ओन्ली हैपन्स फॉर स्पेसिफिक पूर्वपदस विथ स्पेसिफिक उत्तरपदस सो द वन सूत्र विच डज नॉट हैव एनी स्पेसिफिसिटी इज षष्ठी षष्ठी सुप् सुपासः समासः तत्पुरुषः विधिसूत्रं षष्ठी तत्पुरुषः विधीयते सुबन्तेन प्राग्वत् अर्थात् षष्ठ्यन्तं पदं समर्थेन सुबन्तेन समस्यते सो षष्ठी विभक्ति कैन कंबाइन विथ एनी सुबन्त वेर देर इज सामर्थ्य एनी रिलेटेड सुबन्त यू कैन कंबाइन षष्ठी सो दट इज वाई इन मोस्ट ऑफ द केसेस षष्ठी तत्पुरुष इज अलाउड इवन इफ अदर तत्पुरुषास कैन नॉट बी डन यू कैन ईजीली डू षष्ठी तत्पुरुष यूजिंग संबंध संबंध सामान्ये षष्ठी भवति तस्याः च समासः अपि प्रायेण सर्वत्र भवति सो इट्स अ वेरी वेरी कॉमन टाइप ऑफ समास षष्ठ्यन्तं सुबन्तेन समस्यते इति सूत्रार्थः राज्ञः पुरुषः राजपुरुषः प्रसिद्धम् उदाहरणम् राजपुरुषः इत्यस्य प्रक्रिया कथं भवति कोऽपि वदति वा राजपुरुषः प्रक्रिया राजन नस् पुरुष सु षष्ठी इत्यनेन समासः सुपो धातु प्रातिपदिकयोः इत्यनेन सुप् लुक् कृते राजन् पुरुष नलोपप्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः अतः राजपुरुष स्वौजस् इत्यनेन सुप्रत्ययः राजपुरुष उ ससजुषोरुः इति ऋत्वे खरवचानेव विसर्जनीयः इति विसर्गः राजपुरुषः सम्यक् तत्र राजन् ङस् पुरुष सु इति अलौकिकविग्रहः सुब्लुकि राजन् पुरुष तत्र यत्र पूर्वपदं नकारान्तं भवति तत्र नकारस्य लोपः भवति नलोपः प्रातिपदिकान्तस्य इति सूत्रमस्ति अतः तेन नकारस्य लोपे राजपुरुष सुप्रत्यये राजपुरुषः इति भवति अयं षष्ठीसमासः एकमेव सूत्रम् अत्र अस्ति सो षष्ठ्यन्तं सुबन्तेन समस्यते इति षष्ठी तत्पुरुषः इतोपि दशनिमेषाः सन्ति अतः अग्रिममपि पठामः कदाचित् प्रथमा तत्पुरुषः इति व्यवहारः भवति प्रौढशालासु व्याकरणपाठनसमये वस्तुतः प्रथमा तत्पुरुषः इति नास्ति इत्युक्ते नास्ति इत्युक्ते किम् अस्माभिः कथं नाम क्रियते द्वितीया श्रितातीतपतित इत्यनेन यः समासः सः द्वितीया तत्पुरुषः तृतीया तत्कृतार्थेन इति यः समासः सः तृतीया तत्पुरुषः इत्येवम् एवं प्रथमाविभक्तिं निर्दिश्य कोऽपि समासः नोक्तः अतः प्रथमा तत्पुरुषः इति व्यवहारः नास्ति किन्तु षष्ठी समासस्य कश्चिद् अपवादः दृश्यते सः समासः एषः पूर्वपराधरोत्तरमेकदेशि नैकाधिकरणे इति सूत्रम् पूर्वापराधरोत्तरं पूर्व अपर अधर उत्तरम् इति चत्वारि पदानि सन्ति एकदेशिना इति तृतीयान्तम् एकाधिकरणे इति सप्तमी
सुप्सुपा समासः तत्पुरुषः। इदं विधिसूत्रम् एकदेशिसमासविधानम्। व्याकरणे अस्य एकदेशिसमासः इति व्यवहारः, अस्य एव प्रथमा तत्पुरुषः इति व्यवहारः क्वचित् दृश्यते। कः अर्थः? एकदेशी नाम अवयवी, अवयविना सह पूर्वादयः, पूर्व अपर अधर उत्तर शब्दाः समस्यन्ते एकत्वसंख्या विशिष्टश्चेद् अवयवी। एकाधिकरणे इत्यस्य अर्थः अस्य विषये अनन्तरं पश्यामः। पूर्वादयः अवयविना सह समस्यन्ते इत्यर्थः। एकदेशः नाम अवयवः, एकदेशी अवयवी, अवयव अवयविभावः। यदि मम हस्तः इति उच्यते, हस्तः अवयवः, अहम् अवयवी, यस्य अवयवः भवति सः अवयवी। एवमेव वृक्षस्य शाखा इत्युक्ते शाखा अवयवः, वृक्षः अवयवी। एवं पूर्वादयः एते सर्वेपि एकदेशवाचकाः। पूर्व अपर अधर उत्तर, दीस् आर् वर्ड्स् विच् इण्डिकेट् अ पार्ट् आफ् संथिङ्ग्। पूर्वः इस् द फ्रण्ट् पार्ट् आर् द अर्लियर् पोर्शन् आफ् संथिङ्ग्। पूर्वशब्दस्य बहवः अर्थाः सन्ति। ईस्ट् दिग्वाचकः अस्ति, कालवाचकः अस्ति, अवयववाचकः अपि अस्ति। एते शब्दाः अनेकार्थकाः, अत्र एकदेशवाचकाः स्वीक्रियन्ते। सो इन् दिस् पर्टिक्युलर् काण्टेक्स्ट् वि टेक् दीस् वर्ड्स् विच् इण्डिकेट् अ पार्ट्। सो पूर्व इस् द फ्रण्टल् पोर्शन् आफ् संथिङ्ग्, अपर इस् द हैण्ड् पार्ट्, द बिहैण्ड् पार्ट् आफ् संथिङ्ग्, अधर इस् द लोवर् पार्ट् आफ् संथिङ्ग्, उत्तर इस् द अप्पर् पोर्शन् आर् द फर्दर् विच् इस् फर्दर् अवे पोर्शन् आफ् संथिङ्ग्। ओके, सो आल् दीस् इण्डिकेट् अवयव। Whenever there is an avayava, there has to be an avayavi. So, ete shabdah avayavina saha samasyante. So, purvaha, the front portion of what? So, the hind portion of what? So, avayavinaha apeksha asti. Avayavi vachakena saha purvadayaha samasyante. Shashti samasapa vadaha. Vastutaha atra shashti samasaha bhavet. यत्र अवयवः अवयवी अस्ति, यथा वृक्षस्य शाखा वृक्षशाखा। सर्वदा अवयवी वाचकस्य षष्ठी विभक्तिः भवति। शाखा अवयवः, वृक्षः अवयवी, वृक्षस्य शाखा। सो अवयविवाचकात् षष्ठी विभक्तिः भवति। मम पुस्तकं मत् पुस्तकं, तत्रापि समासः अस्ति। राज्ञः हस्तः राजहस्तः, राज्ञः पादः राजपादः, गुरोः चरणः गुरुचरणः, सर्वत्रापि अवयविवाचकस्य षष्ठीविभक्तिः भवति। यत्र षष्ठीविभक्तिः अस्ति तत्र षष्ठी इत्यनेन समासः भवति। षष्ठी इत्यनेन समासः भवति चेत् कस्य पूर्वनिपातः भवति? षष्ठ्यन्तस्यैव पूर्वनिपातः भवति। गुरुचरणः, वृक्षशाखा, राजपुरुषः उपसर्जनत्वात् षष्ठ्यन्तस्य पूर्वनिपातः भवति। तस्य अपवादत्वेन अत्र उच्यते एकदेशिना। वस्तुतः एकदेशी एव षष्ठ्यन्तः। अत्र पूर्व अपर अधर उत्तरम् इति प्रथमान्तम्, अतः अस्य पूर्वनिपातः भवति। सो दिस् सूत्र इट् रिवर्सस् द पूर्वनिपात। Actually, when you do a Shashti Samasa, you could do a Shashti Samasa here. Because the Ekadeshi is always Shashtyanta. Shashti ityanena samasaha bhavati. Kintu samasaha bhavati chet Shashtyantasya purvanipataha bhavati. Atratu Shashtyantasya uttaratra shravanam ishyate. Ataha Shashti Samasasya apavadatvena idam sutram uchyate. Udaharanam pashyamaha jnayate. Kayasya purvam. इत्यस्ति। कायस्य पूर्वं, कायः शरीरं, शरीरस्य पूर्वभागः, द फ्रंट पोर्शन ऑफ द शरीर।
right? So kayasya purvam, kaya ngas purva su, purva purva paradharottaram ekadeshi naikadhikarane ityanena tatpurusha samasah kriyate. Purva shabdah avayavi nama kayah tena saha samasyate. Supodhatu pratipadikayoho ityanena subluk bhavati. Atra yadi shashti iti sutrena vayam samasam kurmaha tada kaya purvaha yatha राज्ञः पुरुषः राजपुरुषः इत्यत्र षष्ठ्यन्तस्य पूर्वनिपातः एवं कायशब्दस्य पूर्वनिपातः भवेत्. किन्तु अत्र पूर्वापराधरोत्तरम् इत्यत्र पूर्वापराधरोत्तरम् इत्यस्य प्रथमानिर्दिष्टत्वात् तस्य पूर्वनिपातः भवति पूर्वकाय. उपसर्जनं पूर्वम् इति पूर्वनिपातः. तस्मात् सुप्रत्ययः तस्य रुत्वं खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गे पूर्वकायः इति भवति न तु कायपूर्वः इति. पूर्वकायः इत्यत्र पूर्वापराधरोत्तरम् एकदेशिना एकाधिकरणे इति एकदेशिसमासः. अत्र विग्रहवाक्ये यत् प्रथमान्तं पूर्वम् इति तस्य आदौ श्रवणमस्ति इत्यतः प्रथमादत्पुरुषः इति व्यवहारः एषः वस्तुतः एकदेशिसमासः. अवगतं? केऽपि प्रश्नाः सन्ति वा? वन् मोमेण्ट्. कोऽपि स्मरति वा पूर्वकाय शब्दस्य प्रयोगः कुत्र अस्ति? प्रसिद्धः कश्चित् श्लोकः अस्ति. ऐ थिङ्क् आल् आफ् यु मस्ट् हव् स्टडीड् इट्. ग्रीवाभङ्गाभिरामं मुहुरनुपतति स्यन्दने दत्तदृष्टिः पश्चार्धेन प्रविष्टः शरपतनभयात् भूयसा पूर्वकायम्. अभिज्ञानशाकुन्तले कालिदासः वदति यदा हरिणः दुष्यन्तात् पलायते तदा पश्चार्धेन पूर्वकायं प्रविष्टः. इट् इस् एस् इफ् इट् इस् ट्रैङ्ग् टु मर्ज् इट्स् हैण्ड् एण्ड् इन् टु द फ्रण्ट् पोर्शन् टु एस्केप् फ्रम् द डिस्टन्स्. शरपतनभयात् भूयसा पूर्वकायं प्रविष्टः. सो इट् इस् ट्रैङ्ग् टु मेक् इट्स् बाडि वेरि स्माल् टु प्रेसेण्ट् अ स्मालर् टार्गेट् फार् द आरो. सो पूर्वं कायस्य पूर्वकायः इति समासः. एवमेव अपरं कायस्य अपरकायः, अधरं पर्वतस्य अधरपर्वतः, द लोवर् पोर्शन्स् आफ् द मौण्टेन्. उत्तरं देशस्य उत्तरदेशः, the north of the country, northern portion of the country. Ekadeshi bhavet asmin samase. Evam purva apara adhara uttarani ekadeshina samasyante saha tatpurusha samasaha shashti samasasya apavadaha bhavati. Ekadhikarane kim purvashchhatrana. पूर्वापराधरोत्तरम् एकदेशिना एकाधिकरणे इत्यस्ति. तत्र सूत्रार्थं पश्यामः चेत् एकत्वसङ्ख्याविशिष्टः चेत् अवयवी, अवयवी नाम एकदेशी, एकत्वसङ्ख्याविशिष्टः, एकम् अधिकरणं. द अवयवी शुड् बि सिङ्ग्युलर्. द अवयव इस् द फस्ट् फ्रण्ट् पूर्वापराधर उत्तर. अवयवी एकवचनान्तः भवेद् इत्यर्थः. अत एव प्रत्युदाहरणं दीयते पूर्वः छात्राणां, द फस्ट् अमङ्ग् स्टूडेण्ट्स् आर् द
earlier one among students ityarthe purvaha iti avayavavachakam chhatranam iti avayavi kintu ekadhikaranam na chhatraha bahavah atra chhatranam iti avayavinaha bahutva samasah na bhavati yatra avayavi ekatva visishtah the avayavi should be ekavachanant then only you have this samasa यदि अवयवी बहुत्व संख्या विशिष्टः भवति तर्हि तत्र समासः न भवति पूर्वच्छात्राणाम् इत्यत्र पूर्वच्छात्रः इति न भवति इत्यर्थः कुत्र शकारः कथं शकारः इति प्रश्नः कुत्र पूर्वच्छात्राणाम् इत्यत्र वा पूर्वस् छात्राणां तत्र समासः नास्ति सन्धिः एव पूर्वः छात्राणां तत्र पूर्वस् इति सकारः तस्य स्तोष्टुनोश्चुः इत्यनेन श्चुत्वं समासः नास्ति तत्र पूर्वश्छात्राणाम् इति व्यस्तः प्रयोगः पूर्वच्छात्रः इति न भवति यथा पूर्वं कायस्य पूर्वकायः एवं पूर्वः छात्राणां पूर्वछात्रः इति न भवति पूर्वः छात्राणाम् इति व्यस्तः एव प्रयोगः जस्ट् वन् डौट् इन् पूर्वः छात्राणां वाट् प्रिवेण्ट्स् इट् फ्रम् गेटिङ्ग् अ समास त्रु षष्ठी पूर्वादीनाम् एकदेशिना सह समासः भवति चेत् एकाधिकरणेनैव द समास द प्रेसेन्स् आफ् द सूत्र इट्सेल्फ् सेस् इफ् देर् इस् अ समास आफ् दीस् वित् द अवयविवाचक देन् द समास हेपन्स् ओन्लि वेन् इट् इस् एकवचनान्त सो देर् इस् नो प्रयोग बेसिकलि छात्रपूर्वः एण्ड् षष्ठी इस् आल्सो न निर्धारणे इफ् यु आर् डूयिङ्ग् इट् एस् षष्ठी देन् इट् शुड् Then you have Nishedha also, Satranam Purva. The last sutra, Idam api ekadeshi samasa vidhayakam sutram, Ardham napumsakam iti, Ardham napumsakam iti ubhayam api prathamantam, Ekadeshina ekadhikarane iti anuvartate, Purvatana sutrate, Ardham एकदेशिना समस्यते तत्पुरुषः समासः सह सुपा इति सर्वम् अस्ति इदमपि विधिसूत्रम् एकदेशिसमासविधायकं समांशवाची अर्धशब्दः नित्यं क्लीवे सः प्राग्वत् वस्तुतः अर्ध इति शब्दस्य अर्थद्वयमस्ति अमरकोशं पश्यामः चेत् भित्तं शकलखण्डे वा पुंसि अर्धः अर्धं समे अंशके अर्धः इति पुल्लिङ्गे प्रयोगः अस्ति तदा कः अर्थः शकलं खण्डं भित्तम् इट्स् अ पीस् अ पार्ट् इत्यर्थे अर्धः इति पुल्लिङ्गे प्रयोगः अर्धं समे अंशके वेन् इट् इस् ईक्वल् पार्ट्स् इट् इस् अर्धं नपुंसकलिङ्गे प्रयोगः चेत् एक्साक्ट् हाफ़् इत्यर्थः यदा पुल्लिङ्गे प्रयोगः तदा कश्चित् भागः वस्तुतः अर्धम् इत्येव न कश्चित् भागः इत्यर्थः अत्र अर्धं नपुंसकं नपुंसकलिङ्गे यः अर्धशब्दः सः अवयविवाचिना समस्यते इति अस्मिन् सूत्रे उच्यते अत एव समांशवाची अर्धशब्दः येन अर्धशब्देन समांशः ईक्वल् हाव्स् उच्यते सः नित्यं क्लीबे क्लीबं नाम नपुंसकं सः समासं प्राप्नोति अवयविवाचकेन सह इत्यर्थः उदाहरणं दीयते अर्धं पिप्पल्याः पिप्पली इति इट्स् अ फ्रूट् आफ् अ ट्री आयुर्वेदे बहुधा उपयुज्यते पिप्पली इति पिप्पल्याः अर्धं One half, an exact half of a pippali. Ityarthe samasah bhavati ardha pippali iti.
यत्र तु समांशः न उपयुज्यते अर्थात् नपुंसकलिङ्गं नास्ति तत्र पिप्पल्याः अर्थः पिप्पल्यर्थः तत्र षष्ठी तत्पुरुषः भवति यदि पुल्लिङ्गशब्दः तदा पिप्पल्याः अर्थः पिप्पल्यर्थः इति षष्ठी तत्पुरुषः भवति यत्र तु पिप्पल्याः अर्धम् इति नपुंसकलिङ्गे प्रयोगः तत्र एकदेशिसमासः तत्र पूर्वनिपातः भवति अर्धपिप्पली इति भवति अत्रापि एकाधिकरणे इत्यस्ति अतः अर्धं पिप्पलीनां सो इफ् यु हव् से 10 पिप्पलीस् तेषाम् अर्धं 5 इत्यर्थे समासः न भवति उभयत्रापि पूर्वापराधरोत्तरम् अर्धं नपुंसकम् उभयत्रापि एकाधिकरणे इति अन्वेति अद्यतनसङ्क्षेपः पञ्चमी तत्पुरुषः अधीतः पञ्चमी भयेन इति प्रथमं सूत्रं भयभीतभीतिभीभिः इति वार्तिककारः वदति स्तोकान्तिकदूरार्थकृच्छ्राणि अपि पञ्चम्यन्तानि क्तप्रत्ययान्तेन समस्यन्ते इति पञ्चमी तत्पुरुषः सूत्रद्वयं यत्र स्तोकान्तिक इत्यादिना समासः भवति तत्र पञ्चम्यास्तोकादिभ्यः इत्यनेन अलुक् अपि भवति पञ्चम्याः लुक् न भवति अलुक् समासः षष्ठी तत्पुरुषस्य एकमेव सूत्रं षष्ठी इति षष्ठ्यन्तं समर्थेन सुबन्तेन समस्यते एकदेशिसमासः सूत्रद्वयमस्ति पूर्वापराधरोत्तरम् एकदेशिनैकाधिकरणे पूर्वादीनाम् अवयववाचकानाम् एकत्वसङ्ख्याविशिष्टेन अवयविना सह समासः भवति पूर्वं कायस्य पूर्वकायः इति अर्धं नपुंसकं नपुंसकलिङ्गे अर्धशब्दस्य एकदेशिना समासः भवति अर्धं पिप्पल्याः अर्धपिप्पली प्रश्नाः पञ्चमी तत्पुरुषसमासं सोदाहरणं ससूत्रं विवृणुत स्तोकादीनां समासः केन सूत्रेण भवति तत्र कः विशेषः अलुक् एव विशेषः तद्विषये लेखनीयम् एकदेशिसमासं ससूत्रं वर्णयत सूत्रद्वयमपि लेखनीयं पूर्वापराधरोत्तरम् अर्धं नपुंसकम् इति अर्धपिप्पली पिप्पल्यर्धः अनयोः भेदं सप्रमाणं निरूपयत अर्थे कः भेदः प्रक्रियायां कः भेदः इति लेखनीयम् भिन्नानां तत्पुरुषसमासानाम् उदाहरणानि उपयुज्य पञ्चवाक्यानि पञ्चसु वाक्येषु अपि यत् समस्तपदं विधीयते समासविधानम् अन्येन अन्येन सूत्रेण भवेत् सो आल् 5 सेण्टेन्सस् शुड् हेव् अ समास डन् यूसिङ्ग् अ डिफरेण्ट् सूत्र एनी सूत्र एनी तत्पुरुष वि हव् डन् सो फार् येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रदेशाय लघुसिद्धान्तकौमुदीम्